सम्प्रति सारस्वतभाषणम् अस्माकं प्रार्थनाम् अङ्गीकृत्य आचार्याः बी महादेवन्वर्याः अत्र समागताः सन्ति। एते हि आधुनिकाः सन्तोपि साम्प्रदायिकाः। तेषां दर्शनेनैव ज्ञायते, तेषां व्याख्यानेन, तेषां ग्रन्थप्रकाशनेनापि इदं ज्ञायते यत् ते अस्माकं संस्कृतभाषायां शास्त्रेषु सनातनधर्मे च विशिष्टम् आदरं, विशिष्टां प्रीतिम् आवहन्ति। तेषां यद्यपि आधुनिकी वृत्तिः, साम्प्रदायिकी प्रवृत्तिः वयं चिन्तयामः, तस्मिन् काले तस्मिन् देशे भगवता श्रीकृष्णेन अर्जुनाय गीता उपदिष्टा। अस्मिन् देशे अस्मिन् काले गीतायाः का तत्र प्रासङ्गिकता इति। किन्तु एतेषां व्याख्यानेन, एतेषां ग्रन्थानाम् अध्ययनेन अस्माभिः ज्ञायते तस्मिन् काले यावन्तः अस्माकं शास्त्रग्रन्थाः प्रकाशिताः आसन् तेषां सर्वेषां महत्त्वं कथं वर्तते, अस्मिन्नपि काले कः महिमा तेषां ग्रन्थानाम् अस्ति, विशिष्य भगवद्गीतायाः अन्येषां ग्रन्थानाञ्च। एतेषां ग्रन्थाः आङ्ग्लभाषायां तु सन्त्येव, विशिष्य अस्माकं सनातनधर्मः एवं उच्चशिक्षणं तथैव सन्ध्यावन्दनम् एवं भगवद्गीतामाश्रित्य टैम्लेस् गीता एण्ड्लेस् ब्लिस् इति ग्रन्थः, एवं मया यावन्तः ग्रन्थाः स्मृताः तेषां नामानि मया उक्तानि, तादृशाः इमे महान्तः सन्ति। इदानीं तानहम् आचार्यान् महादेववर्यान् प्रार्थये सारस्वतभाषणं विधातुम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। भारती करुणापात्रं भारती पदभूषणं भारती पदमारूढं भारती तीर्थमाश्रये विद्या विनयसम्पन्नम् वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विधिशेखरभारतीम्। नित्यप्रातस्मरणीयानां श्री आदिशंकर भगवत्पाद गुरुपरम्पराणाम् अविच्छिन्नपरम्पराणां प्राप्तानां अस्माकं गुरुवर्याणां श्रीचरणानां महासन्निधानवर्याणां श्री श्री भारती तीर्थस्वामी पादानां च अस्माकं सन्निधानवर्याणां श्री विधुशेखर भारती श्रीचरणानां पादारविन्दौ च आदौ अनन्तकोटिनमस्कारान् समर्प्य अत्र सम्मिलिताः संस्कृतमहापण्डिताः, अध्यापकाः, संस्कृतछात्राः, संस्कृत अभिमानिनः, संस्कृतज्ञः सर्वेषामपि मम नमस्कारान् आदौ सूचयामि। भारतदेशः अद्यतनपरिस्थितिं विषये यदि वयं पश्यामः, एकं विशेषस्थानम् अस्माभिः इदानीं प्राप्तम् इति अहं मन्ये। न केवलं भारतदेशस्य, यस्य कस्यापि देशस्य 3-4 शतमानेषु एकवारं यदा कदापि उत्तमः अवकाशः प्राप्स्यते, अस्मिन् परिस्थित्यां वयं सर्वे अद्य भवामः। एकः सुवर्ण अवकाशः अस्माभिः प्राप्तः अद्य।
पञ्चविंशति वर्षेभ्यः पूर्वम् एवं वक्तुं बहु कष्टम्। किमर्थम् इत्युक्ते अद्य सर्वकारैः अस्माकं सांस्कृतिकविषये किञ्चित् आधारः यथा पूर्वम् आसीत् तत् उद्देश्य किञ्चित् अधिकम् इति वक्तुं शक्नुमः। ते प्रदर्शयन्ति, यावत् शक्यम् आनुकूल्यमपि कारयन्तः सन्ति। एतादृश अवकाशः पुनरेकवारं कदा भविष्यति इति अहं न जानामि। किमर्थम् इत्युक्ते एवमेव भविष्यति यदा कदापि। तस्मात् अस्माभिः एतस्य अवकाशस्य उत्तम उपयोगम् अस्माभिः करणीयं, तदेव मुख्य अंशः। तस्मिन् विषये एव किञ्चित् वक्तुम् इच्छामि, तावदेव। अत्र अहं तु मम पूर्व अध्ययनं सर्वम् IIT मध्ये अभूत्। 35 वर्षेभ्यः अधिकम् अहम् IIM मध्ये प्राध्यापकरूपेण कार्यं कृतवान्। तस्मात् तस्मिन् क्षेत्रे किम् इदानीं किं भविष्यति इति किञ्चित् सम्यक् ज्ञास्यते मया। भारतीयज्ञानपरम्पराणां विषये तेषाम् आसक्तिः अधिका जाता इदानीं। 5 वर्षेभ्यः पूर्वं भारतीयज्ञानपरम्पराणां विषये अस्माभिः किमपि विशेषतया करणीयम् इति मनसि विधाय पूर्वकारैः किञ्चित् आनुकूल्यं कृतवन्तः इति कारणेन IKS डिविजन् इति अस्माभिः आरम्भं कृतम्। अस्मिन् वर्षे केवलं स्टाटिस्टिक्स् रूपेण वक्तुम् अहम् इच्छामि। केवलम् अस्मिन् वर्षे प्रतिवर्षम् IKS डिविजन् द्वारा फंड इत्यादिकम् आवश्यकं चेत् प्रपोजल् वयं यच्छामः। एवं भविष्यत्येव। 18 अस्माकं क्षेत्रे अपि वयं कुर्वन्तः स्मः तादृशम्। अस्मिन् वर्षे IKS सेंटर इति तत्र 30 लक्षकाणि रूप्यकाणि वर्षद्वयं यावत् अस्माभिः दीयते। तत्र किञ्चित् विशेषतया IKS विषये संशोधकार्यं अथवा किं नूतन कोर्सस् यत्किमपि करणीयं तदर्थं साहाय्यं कर्तुम् अवकाशः अस्माभिः करणीयम् इति मनसि चिन्त्य IKS सेंटर प्रपोजल् इति अस्ति। अस्मिन् वर्षे 600 अधिक प्रपोजल्स् आगतम्। 625 अहं न जानामि, स्पष्टतया न जानामि। इत्युक्ते अत्र शैक्षिककेन्द्रे हायर एजुकेशन डिपार्टमेंट यूनिवर्सिटी विश्वविद्यालये यदि वयं पश्यामः सर्वेषां IKS विषये अस्मत् सदृशाः सांस्कृतिकविषये स्क्रिप्चर्स् अस्माकं नालेड्ज् कार्पस् इति वदन्ति तस्मिन् विषये एकस्मिन् सन्दर्भे मया किञ्चित् भाषणं कृतं। तत्पूर्वं मया सम्यक् न अवगतं राष्ट्रियसंस्कृतविद्यापीठे किं प्रचलति। 40 वर्षेभ्यः अधीताः इति मनसि मम सन्देहः आसीत्। इत्युक्ते कीदृशविषयाः कस्मिन् विषये किं भविष्यति इति। तेषां जालपुटे मया दृष्टं। तत्र तदा 2017 भवतु, 9 वर्षेभ्यः पूर्वमिति अहं मन्ये। तत्र जालपुटे 1200 PhD थीसिस् टैटिल् वर्तते। केषु विषयेषु संशोधनम् अस्माभिः तेषाम् ऐतिहासिकविषयः आरम्भतः 27 पर्यन्तं कस्मिन् विषये तैः कृतम् इति सम्पूर्णं तत्र लिस्ट् अस्ति। 1200 PhD थीसिस् टैटिल्स् कस्मिन् विषये संशोधनं कृतम् इत्यादिकं वर्तते। मुरलीधर शर्मा इति कुलवर्यः आसीत् तदा। तैः सह अहं किञ्चित् तस्मिन् विषये चर्चां कृतवान्। तत्र मम एकः आतङ्कः आसीत् तदा। 1200 थीसिस् यदि वयं पश्यामः तत्र केवलं 2-3 किञ्चित् आधुनिक सामाजिक विषयेषु सांस्कृत विषयस्य कथं प्रयोजनम् इति एतया दृष्ट्या संशोधनं न अभूत्। अहं मुरलीधरवर्यं किञ्चित् प्रार्थनां कृतवान्, यदि तस्मिन् विषये संस्कृतक्षेत्रे ये कार्यं कुर्वन्ति यदि ते तस्मिन् विषये किञ्चित् इतोपि अधिकं अस्माकं शोधकार्यं यदि वयं कर्तुं शक्नुमः तर्हि
बहु लाभाय भवति इति। किमर्थम् इत्युक्ते भारतीयज्ञानपरम्परा इति यदि वयं चिन्तयामः, समाजे सामान्यजनेषु एवं चिन्तयन्ति, भारतीयज्ञानपरम्परा इत्युक्ते केवलं वेदाङ्गः तावदेव इति। तत् अधिकतया तेषां दृष्टिः नास्ति। प्रायः ते चिन्तयन्ति IKS इण्डियन् नालेज् सिस्टम् इत्युक्ते शास्त्रीयविषयः, किञ्चित् रिलिजियस्, वर्गीयः इत्यादि भिन्नभिन्नदृष्टिः तेषां मनसि वर्तते। परन्तु यदि वयं पश्यामः, तत्र विशेषतया भिन्नभिन्नविषयेषु शोधकार्यं पूर्वजैः कृतम्। उदाहरणार्थं यदि वयं गणितशास्त्रं यदि वयं स्वीकुर्मः, गणितशास्त्रे अस्माभिः किं कृतम् इति इदानीं शोधकार्यम् आरम्भः अभूत्। किम् अस्माभिः केरला स्कूल् मैथमेटिक्स्, केरला स्कूल् आफ् मैथमेटिक्स् मध्ये विशेषतया इदानीं शोधकार्यम् अस्माभिः आरब्धम् आसीत्। 1983 मध्ये कंप्यूटर साइंस अस्मिन् संदर्भे क्षेत्रे डीप ब्रूइन् सीक्वेन्स् इति एकं नूतन विषयं घोषितम् आसीत्। डीप ब्रूइन् सीक्वेन्स् विषये यदि अस्माभिः तत् किञ्चित् दृष्टं, द ऐडिया ऑफ डीप ब्रूइन् सीक्वेन्स् इति किम् अस्ति, तत् अस्माकं छन्दशास्त्रे वर्तते। तत्र यमाता राजबाण सलगम् इति केवलम् एतत् यदि वयं स्वीकुर्मः, सूत्रं स्वीकृत्य वयं यदि पश्यामः, तत् डीप ब्रूइङ्ग् सीक्वेन्स् आफ् लेंथ 3 इति इदानीं वक्तुं शक्नुमः। तत्र लघु सन्दर्भे एकं बीजं वयं एकम् इति बीजं वयं स्थापयामः, गुरु इति सन्दर्भे शून्यम् इति यदि वयं स्थापयामः, सम्पूर्णतया बैनरी मैथ्स् विषये तत्र विशेष व्यवस्थाः कृताः सन्ति। न्यूनात् न्यूनं 2300 वर्षेभ्यः पूर्वम् अभूत् इति वयं सर्वं जानीमः। उद्दिष्ट नष्ट इत्यादिकं यदि वयं पश्यामः, आधुनिक बैनरी मैथमेटिक्स् मध्ये के विषयाः ते चिन्तयन्ति, तेषां विशेष अवगमनं तदा आसीत् इति इदमिदानीम् अस्माभिः किञ्चित् ज्ञातं वर्तते। एवं केरला स्कूल् मध्ये तत्र नारायणपण्डितः इति 1499 मध्ये तत्र सर्वतोभद्रगणितम् इति वदन्ति संस्कृतभाषायाम्। आङ्ग्लभाषायां पैन् डायगोनल् मैजिक् स्क्वायर इति वदन्ति। एकं 4x4 मैट्रिक्स् यदि वयं स्वीकुर्मः, तत्र प्रत्येकं कालं प्रत्येकं रो एतस्य यदि वयम् आहत्य किं भवति इति यदि वयं पश्यामः, तत्सर्वं समानतया भवति। प्रैमरी डायगोनल् अपि समानतया भवति। अनन्तरम् एतत् मैट्रिक्स् एवं न चिन्तयन्तु, शीट् इति न चिन्तयन्तु, वयं सिलिण्डर् इति वदामः, टारस् इति वदामः। यदि तादृशदृष्ट्या यदि वयं पश्यामः, तत्र डायगोनल्स् अत्यधिकं वर्तते। किमर्थमित्युक्ते 3 अनन्तरं द्वितीयः तत्र चतुर्थः तत्र भविष्यति, सिलिण्डर् मध्ये अन्यत्र भविष्यति। एवं सर्वत्र समानतया एतत् आहत्य समानं भवति इति इदानीं 1928 मध्ये इन् मैथमेटिक्स् गणित विभागः इन् नार्त् अमेरिका, ते एतत् प्राब्लम् एकवारं विशेषतया ते किञ्चित् चर्चां कृत्वा केवलं 9 सॉल्यूशन्स् पासिबल् इति उक्तवन्तः। तावदेव कर्तुं शक्यते इति 1920 मध्ये। नारायणपण्डितैः विशेषतया तस्य अल्गारिदम् इत्यादिकं दत्तं, त्वरगति इति तत् कथं करणीयं, रिसल्ट्स् बहु विशेषतया तैः सज्जीकृतम् आसीत्। तस्मिन् सन्दर्भे नारायणपण्डितैः उक्तं 383 डिफरेंट वेज यू कैन पुट दोस् 16 नंबर्स। तत्र 4x4 मैट्रिक्स अस्ति इति कारणेन ओन्ली 1928 इन् यूनैटेड् स्टेट्स् अस्मिन् विषये निरूपितम्। एवं भिन्नभिन्नरीत्या अस्माभिः भारतीयज्ञानपरम्पराणां विषये बहु अस्माभिः कृतं वर्तते। मेटल् वर्किंग विषये विशेषतया अस्माभिः कृतं वर्तते। टिल् 16th century भारत विहाय अन्यत्र जिंक कथं सेपरेट करणीयम्, ओर् फ्रम् ओर् जिंक कथं प्यूर् मेटल् कथम् अस्माभिः स्वीकरणीयम् इति तद् ज्ञानं न आसीत्। इट् वास् ओन्ली इन् इण्डिया 3000 years back। तत्र 500 डिग्री सेण्टिग्रेड् यदि भवति, जिंक कम्स् औट् आफ् द जिंक ओर्। 550 डिग्रीस् मध्ये जिंक ऑक्साइड भवति, मध्ये एतस्य अस्माभिः स्वीकरणम्।
स्वीकरणीयं नो चेत् जिङ्क् आक्सैड् भवति 550 डिग्री सेण्टिग्रेड् मध्ये जिङ्क् आक्सैड् भवति तस्मात् 500 डिग्री 550 डिग्री एतयोः मध्ये एतत् मेटल् लोहस्य कथञ्चित् अस्माभिः तत् स्वीकरणीयं तस्मिन् विषये अस्माभिः बहु चिन्तितं 2000 वर्षेभ्यः पूर्वम् यदि वयं बिहार् मध्ये वा यत्र कुत्रापि गत्वा इफ् यु सी आल् द बुद्धिस्ट् मान्युमेण्ट्स् तत्र जिङ्क् अलाय्स् वर्तते तत्र इत्युक्ते 2000 वर्षेभ्यः पूर्वम् अस्माभिः जिङ्क् उलोहस्य कथम् उपयोगं करणीयं तत् सज्जीकरणीयं तस्य कीदृश उपयोगाः अस्माभिः कर्तुं शक्यते इति एतस्मिन् विषये विशेषतया चिन्तितं वर्तते एवमेव स्टील् मध्ये एकं वक्तुम् इच्छामि एतत् सर्वम् अस्माभिः कृतं तत्र स्टील् इति यदि वयं वदामः रसायनशास्त्रे यदि वयं पश्यामः स्टील् इत्युक्ते फेरस् कार्बन् अलाय् इति वदन्ति अयन् मध्ये किञ्चित् कार्बन् यदि वयं योजयामः तत् स्टील् भवति तथैव वास्तविकतया तथैव स्टील् तत्र मार्गद्वयं वर्तते राट् अयन् इत्युक्ते तत्र कार्बन् नास्ति केवलम् अयः एव अस्ति राट् अयन् स्वीकृत्य तत्र कार्बन् अस्माभिः किञ्चित् स्थापनीयं स्टील् भवति एकः मार्गः एषः द्वितीयः मार्गः कास्ट् अयन् इति अस्ति तत्र अधिकतया कार्बन् वर्तते ततः अस्माभिः कार्बन् निष्कासनीयं सो मार्गद्वयं वर्तते इदानीम् अस्माभिः ज्ञातं भारतदेशे द स्टील् मेकिङ्ग् कथम् अस्माभिः स्टील् सज्जीकरणीयम् इति यदि वयं चिन्तयामः ते राट् अयन् स्वीकृत्य ततः स्टील् कुर्वन्तः सन्ति अन्यत्र कास्ट् अयन् स्वीकृत्य ततः कार्बरैसेशन् इति वदन्ति एतत् विशेषपदं तत्र वर्तते अत्र वैशिष्ट्यं किम् इति यदि वयं चिन्तयामः राट् अयन्तः यदि वयं स्टील् स्वीकुर्मः तस्य समयस्य अवकाशः अति न्यूनम् आवश्यकम् वाट् इण्डियन्स् वर डूइङ्ग् इन् 7 hours एतत् कर्तुं विदेशीयाः 14 दिनानि यावत् प्रयत्नं कृतवन्तः इति इदानीं संशोधनम् इत्यादिकं वर्तते इत्युक्ते प्रत्येकं क्षेत्रं यदि वयं पश्यामः तत्र अस्माभिः बहु कृतं वर्तते अस्मत्सदृशेषु क्षेत्रेषु तत् अवगन्तुं महान् क्लेशः किमर्थं ते सर्वं संस्कृतभाषायां वर्तते तस्य अवगमने क्लेशः तथापि बहु प्रयत्नेन वयं कुर्वन्तः सन्ति यदि भवत्सदृशाः तत्र भागं स्वीकृत्य वयं मिलित्वा यदि वयं कार्यं कुर्मः विशेषतया बहु विषयानि अस्माभिः बहिरानेतुम् अवकाशः लभ्यते मया एतदपि श्रुतं तत् बृहत् संहितायाम् एकः अध्यायः अस्ति तत्र पञ्चविध पुरुषस्य स्वरूपः पञ्चविध स्त्री स्वरूपः ह्यूमनाइड् इति वदन्ति आङ्ग्लभाषायां तस्य कंप्लीट विवरणं तत्र वर्तते इति यदि तेन कारणेन अस्माभिः शिल्पकार्यं विशेषतः ऐकोनोग्राफी इति वदन्ति तत्सर्वं बहु अतिलक्षणेन अस्माभिः क्रियते इत्यादि भिन्न रीत्या शोधकार्यम् इदानीम् अस्माभिः अस्मिन् क्षेत्रे प्रारब्धं परन्तु यदि भवत्सदृशाः तत्र सम्मिलन्ति इतोपि अग्रे गन्तुं महान् अवकाशः वर्तते तदर्थं यावत् प्रयत्नम् आवश्यकं तावत् अस्माभिः छात्रैः करणीयम् अस्माभिः अध्यापकैः करणीयम् अत्र इदानीम् अधिक अवकाशः सर्वकारैः कल्पितः वर्तते अस्मिन् वर्षम् आरभ्य बहु एतत् फण्ड् इत्यादिकम् अत्यधिकम् अभूत् IKS मध्ये 20 times इति अहं मन्ये तस्मात् धनस्य अभावः नास्ति शोधकार्यं यदि वयं कर्तुम् उद्युक्ताः उचितरीत्या अस्माभिः किञ्चित् प्रपोजल् आनीय यदि वयं तत्र गन्तुं यदि अवकाशः अस्ति निश्चयेन विशेषतया भारतीयज्ञानपरम्पराणाम् इतोपि अग्रे नेतुम् उत्तमः सुवर्ण अवकाशः अस्माभिः सम्यक् उपयोगं शक्यते इति एकः विषयः द्वितीयः एतत् वक्तुम् इच्छामि अत्र AI मध्ये इदानीं सर्वं AI अभूत् इति सर्वे वदन्ति यत्किमपि आवश्यकं वयं सर्वे आर्टिफिशियल् इंटेलिजेन्स् मध्ये गच्छामः तत्र यदि वयं इदानीन्तन परिस्थितिः एषा अस्ति यत्किमपि आवश्यकं वयं गूगल् मध्ये प्रवेश्य तस्य उत्तरं प्राप्तवन्तः स्मः इतः परम् इतोपि अधिकं गन्तुम् अवकाशः अस्ति इति सर्वैः घोषितं वर्तते तत्र एकः महान् समस्या वर्तते
धार्मिकविषये यदि वयं ए मध्ये अन्तर्प्रवेशं कुर्मः, किमर्थम् ए इत्युक्ते किं, तत्र यत् सज्जीकृतं तत् अवगम्य तत् उपयुज्य यत् आवश्यकं तत् प्रतिददाति, एतदेव ए इति अस्माभिः वक्तुं शक्यते। अत्र सांस्कृतिकविषयेषु सनातनधार्मिकविषयेषु ये रेपोसिटरी जालपुटे ये विषयाः सन्ति एते सर्वे अति न्यूनाः, एकः विषयः। द्वितीयः, एते वास्तविकतया एते सर्वे अन्यथा वदन्ति, वास्तविककथां तत्र नास्ति। किमर्थं ते बहवः विदेशीयाः तस्मिन् विषये किमपि लिखित्वा तत्र स्थापितवन्तः। यदि आगामि 10 वर्षेभ्यः पूर्वं विशेषतया अस्माभिः एतत् सर्वं समीचीनतया यदि वयं न स्थापयामः तर्हि पुनरेकवारम् अस्माकं विषयस्य अन्यदृष्टिः, अन्यथा एतस्य प्रचारः इत्यादि भविष्यति, तदपि असमीचीनम् इति अहं मन्ये। तस्मात् ये विषये अपि बहु दायित्वम् अस्माभिः वर्तते। किमर्थम् इत्युक्ते अद्यतनपरिस्थितिः एषा अस्ति, बहवः एतत् सांस्कृतिक एतत् लिटरेचर् संस्कृतभाषायां ये सन्ति अस्माकं सनातनधर्मस्य एतत् सर्वम् इंडेक्सबल नास्ति, रीडबल नास्ति, सर्वम् इमेज् मध्ये अस्ति। एतस्य सम्पूर्णतया अस्माभिः एतत् परिवर्त्य आधुनिक समाजे ये इच्छन्ति तत् अनुसृत्य नूतनविषयान् तत् अन्यथा अपि उल्लेख्य अस्माभिः स्थापनीयं वर्तते। यदि अस्मिन् कार्ये किञ्चित् मन्दवेगेन यदि वयं गच्छामः तर्हि ये अन्यत्र नयति इति मम महान् एतत् समस्या वर्तते मम मनसि। तदर्थमपि अस्माभिः प्रयत्नं करणीयम् इति अपि किञ्चित् भवतः पुरतः उपस्थापितुम् इच्छामि। अस्मिन् सन्दर्भे अत्र एतत् परिसरः विशेषपरिसरः, भगवत्पादानाम् आचार्यपादानां दृष्टिगोचरे सदा वयं भवामः इति सर्वेषां महान् भाग्यविषयः एषः। तस्मात् वयं सर्वे एतस्मिन् विषये भाग्यवन्तः इति उक्त्वा अस्मिन् सन्दर्भे केचन वाक्यानि वक्तुम् अवकाशः अपि मया प्राप्तः आचार्यपादानाम् अनुग्रहेण। तदर्थमपि मम कृतज्ञतां समर्प्य अत्र विरमामि। नमस्काराः। प्राच्य पाश्चात्य विद्ययोः संगमन रूपेण विशिष्टेन व्याख्यानेन वयं सर्वे प्रबोधिताः स्मः। अहं सर्वेषां पक्षतः आचार्येभ्यः महादेवन्वर्येभ्यः धन्यवादान् वितनोमि। इदानीम् अभ्यागतानां सम्माननं परिसरनिदेशकाः आचार्यः सुब्रावीभट्टवर्याः सम्प्रार्थ्यन्ते अभ्यागतानाम् आचार्याणां महादेवन्वर्याणां सम्माननार्थम्। आचार्यः बालाजीवर्याः नवीनहोळ्ळ महाभागाश्च सम्प्रार्थ्यन्ते।